हाँ जी। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। श्रीसदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। श्रीगुरुभ्यो नमः। नमः शङ्करशारदाभ्यां भगवद्भ्यः सर्वेभ्यः नमस्कारः। वयं पूर्वनीतिशतकम् इति काव्यम् अधीयामहे। तत्र इदानीं दुर्जनस्य दुर्विनीतस्य कीदृशः गर्वः आसीत्, कीदृशी अल्पज्ञता आसीत्, सा च अल्पज्ञता कथमिव पुनश्च कथमिव सः दुर्गुणः दुर्विनीतस्य शरीरात् व्यपगतः इति ज्ञातम् आसीत्। तत्सम्बद्धः एव अद्यतनश्लोकस्य प्रसङ्गः एव अस्ति। क्षुद्रः यः प्राणी भवति, नाम यस्मिन् जने क्षुद्रता भवति, क्षुद्रः प्राणी निन्दितमपि वस्तु स्वीकृतं तद् त्यक्तुं न प्रयतते। समाजदृष्ट्या निन्दितम् अत्यन्तं हेयं वस्तु स्वीकृतमपि सः क्षुद्रप्राणी दुर्बुद्धिः त्यक्तुं न समर्थो भवति इति समाजे सर्वैरपि दृग्गोचरीक्रियते, अनुभूयते एव सामान्यजीवने। तमेव आशयम् एषः श्लोकः कथयिष्यति। हरिणी छन्दसा श्लोकः वर्तते। तदादौ उच्चरे प्रेमीकुलचितं लालाक्लिन्नं विगन्धिजुगुप्सितं निरुपमरसं प्रीत्या खादन् नरास्थिनिरामिषम् सुरपतिमपि स्वापार्श्वस्थं विलोक्य न शङ्कते न हि गणयति क्षुद्रः जन्तुः परिग्रहफल्गुताम्। अयं श्लोकः हरिणी वृत्तेन। पदच्छेदं कुर्मः। प्रथमं कृमिकुलचितम् इति एकं, लालाक्लिन्नम् इति एकं, विगन्धि इत्येकं, जुगुप्सितम् इत्येकं, निरुपमरसम् इत्येकं, प्रीत्या इत्येकं, खादन् इत्येकं, नरास्थि इत्येकं, निरामुषम् इत्येकं पदं, सुरपतिम् इत्येकम् अपि इत्येकं, श्वा इति पार्श्वस्थम् इत्येकं, विलोक्य इत्येकं, न इत्येकं, शङ्कते इति, न इत्येकं, हि इत्येकं पदं, गणयति इत्येकं, क्षुद्रः क्षुद्रः क्षुद्रो अस्ति क्षुद्रः पदच्छेदे इत्येकं, जन्तुः इत्येकं, परिग्रहफलभूताम् इत्येकम्। एवं भवति पदपरिचयः। परिग्रहफलभूतां निरामिषं लालाकिन्नं कृमिकुलचितं निरुपमरसं नरास्थि विगन्धि सुरपति
इत्यादीनि पदानि समास सहितानि सन्ति, तद अतिरिक्तानि पदानि असमस्तानि सन्ति। पदच्छेदे जाते तावत् पदपरिचयः भवति। कृमिकुलचितम् इति यत् समस्तं पदं, तत्र कृमि इति पदं क्रमोपादविक्षेपे धातोः इन प्रत्ययेन कृमि इति पदं सिद्ध्यति। सिद्धः शब्दः हरिशब्दवत् प्रचलति। हरि इकारान्तः पुल्लिङ्गः हरिशब्दः तद्वत् चलति। कुलम् इति पदं समूहवाचकं, वंशवाचकं, परम्परावाचकम् इति पदं नपुंसकलिङ्गे भवति। तो कृमि कुलम्। चितम् इति पदमस्ति। चीय चयने धातोः तप्रत्ययेन चितम् इति पदं सिद्ध्यति। तो कृमि, कृमीणां कुलं कृमिकुलम्। तेन चितम् अत्र चितम् एवं पदं दृश्यते। पदमिदं समस्तं तत्र द्वितीया विभक्तौ एकवचने नपुंसक लिङ्गे पठितं वर्तते। लालाक्लिन्नम् इदमपि समस्तं लाला इति एकं पदं, क्लिन्नम् इति एकं पदं। लाला इति पदं लल ईप्सायाम् इति धातुः, तादृशात् धातोः णिच् प्रत्ययेन लालयति इति भवति। लल ईप्सार्थक धातोः णिच् प्रत्ययेन पुनः अच् प्रत्ययः क्रियते। लाल इति शब्दः सिद्ध्यति। स्त्रीत्वे विवक्षा विशेषे टाप् प्रत्ययः भवति, लाला इति पदं भवति। लल् धातुः णिच् प्रत्ययः तदनन्तरम् अच् प्रत्ययः तदनन्तरं च टाप् प्रत्ययः। लाला शब्दोऽयं रमाशब्दवत् चलति। क्लिन्नं तत् क्लिद् आर्द्रीभावे इति कश्चित् धातुः। क्लिद् इत्यस्य अर्थः आर्द्रीभावः, आर्द्रितं भवति इति। तादृशात् धातोः त प्रत्ययेन क्लिन्नम् इति रूपं सिद्ध्यति। पदमिदं त्रिषु लिङ्गेषु चलति कृदन्तम्, अतः अत्र नपुंसकलिङ्गे द्वितीया विभक्तौ एकवचने पठितं लाला क्लिन्नम्। लाला इत्यस्य अर्थः भवति मौखिक जलस्रावः, मौखिकः जलस्रावः। पदार्थखादनानन्तरं मुखात् यः जलस्रावः भवति स एव भोजनं द्रढयति, तस्य नाम लाला। क्लिन्नं नाम आर्द्रितं, आर्द्रीभूतं। विगन्धि एवं तु गन्धि इति शब्दः तु बहुधा साधयितुं शक्यते, किन्तु अत्र विगन्धि इति शब्दः पठितः। अत्र विकृतः, वि इत्यस्य अर्थः विकृतः, गन्धि इति शब्दः गन्धः, घ्राण घ्राणानुभवः, घ्राणेन्द्रिय प्रत्यक्ष विषयः यस्य सः भवति विगन्धि। विगन्धि इत्यस्य विकृतः गन्धः दुर्गन्धः इति, यस्य सः विगन्धि। तो अत्र विगन्धि इति पदं विगन्धि विगन्धिनी विगन्धीनि, यतोहि नपुंसकलिङ्गे तृतीया विभक्तौ एकवचने पठितं। नाम दुर्गन्धयुक्तम् इति अर्थः। विउपसर्ग पूर्वात् गन्ध शब्दात् इनि प्रत्ययेन मतुवर्थक इनि प्रत्ययेन विगन्धि इति शब्दः सिद्ध्यति, तस्य अर्थः भवति दुर्गन्धयुक्तम्। शब्दोऽयं
विशेषणीभूतः त्रिषु लिंगेषु चलति अत्र नपुंसकलिंगे पठितः। जुगुप्सितम्, जुगी युगी अनेन क्रमेण धातूनां पाठः वर्तते। जुगी जुगुप्सायाम् इति कश्चित् धातुः घृणाकरणम् इति जुगुप्सायाः अर्थः भवति। जुगे जुगुप्सायाम् इति धातोः त प्रत्ययेन जुगुप्सितम् इति रूपं भवति। द्वितीया एकवचने नपुंसकलिंगे जुगुप्सितम् इति। नरास्ति इत्यस्य विशेषणमेव सर्वम्। निरुपमरसम्, अत्र निरुपमरसम् इति पदे निरुपमरसः इति द्वयोः समासः। आदौ तु निरुपम इति पदमेव समासयुक्तं स्वतः स्वयमेव। तो इदानीं निरुपम इत्यस्य अर्थः निरुपमः नाम यस्य उपमा तुलना कर्तुं न शक्यते, निरुपम भवति। नाम अपूर्वः। रसः इति शब्दः बहुषु अर्थेषु पठितः, अत्र स्वादविशेषे अर्थः। रसः नाम स्वादः। रस आस्वादने धातुः वर्तते। अच प्रत्ययेन रस इति शब्दः सिद्ध्यति। रस इति शब्दः रस आस्वादने धातोः अच प्रत्ययेन रस इति शब्दः सिद्धः पुल्लिङ्गे। निरुपमः इत्यस्य अर्थः अपूर्वः अद्वितीयः। रसः इत्यस्य अर्थः स्वादः। द्वयोः पदयोः अत्र बहुव्रीहिसमासेन निरुपमरसम् इति पदं भवति। नरास्ति इत्यस्य विशेषणम्। क्षम्यतां, प्रीत्या, प्रीण्य प्रीणने धातुः प्रीणाति, प्रीणन् प्रीणीतः एवं भवति। नाम देवीं प्रीणाति, देवी को प्रसन्न करता है इत्यस्मिन् अर्थे प्रीण धातु। तादृशा धातुः तेन प्रत्ययेन प्रीतिः इति शब्दः सिद्धो भवति। प्रीण धातुः तेन प्रत्ययेन प्रीतिः इति शब्दः मति शब्दवत्। तृतीया एकवचने प्रीत्या इति शब्दः भवति, नाम प्रसन्नता पूर्वकम् इति अर्थः। खादन् खाद्रिभक्षणे इति धातुः। तथा भूता धातुः शत्रुप्रत्ययेन पुल्लिङ्गे खादन्, स्त्रीलिङ्गे खादन्ति, नपुंसकलिङ्गे खादत् खादति खादन्ति एवं रूपाणि भवन्ति। तत्र पुल्लिङ्गे अस्ति शत्रन्तं रूपं खादन्। नरास्थि, अत्र खादत् इति नास्ति, खादन् एव शब्दः अस्ति। अत्र एवं न चिन्तनीयं तकारस्य स्थाने नकारः जातः, एवं न, केवलं वर्णसंयोजनम् अस्ति। नरास्थि, तो नरास्ति इति पदे समासः अस्ति इति इकारान्तः नपुंसकलिङ्गशब्दः। अस्ति दधि सक्तक्ष्णो मनङ्, अस्ति दधि सक्तक्ष्णो इति कश्चित् किमपि सूत्रं वर्तते, अर्धमेव स्मृतम्। तो इकारान्तः शब्दः दधि शब्दवत् चलति। अत्र नरस्य अस्ति नरास्ति, मनुष्य अस्ति इति कीकस विशेषः। द्वितीय एकवचने अस्ति शब्दः। अस्ति अस्तिनि अस्तीन् अस्ति द्वितीय एकवचने पठति। निरामिषम्, आमिषम् अत्र मिश् श्लेषणे धातोः घञ प्रत्ययेन आङ् उपसर्ग सहितेन मिश् श्लेषणे धातोः मिश् भोजने इत्यपि धातुः। तादृशात् धातोः घञ प्रत्ययेन आमिष आमिषमिति पदं सिद्धं भवति। अत्र आमिषमित्यस्य अर्थः भवति शुष्कमांसम्। तो शुष्कमांसभोजनम्। आमिषभोजन भिन्नं निरामिषम् इति अर्थः। तो निरामिषम् इत्यस्य अर्थः मांसशून्य भोजनम्।
निरामिषमिति पदं नपुंसकलिङ्गे तृतीया एकवचने पठितम्। सुरपति सुरशब्दः देवतावाचकः, सुरस्य पतिः सुरपतिः इन्द्रवाचकः अस्ति। पति शब्दस्य समासः अस्ति, अतः समासवेलायां पतिशब्दः हरिशब्दवत् भवति। घी संज्ञा भवति। सुरपतिं द्वितीया विभक्तौ एकवचने। अपि इति पदम् अव्ययम्। श्वा इति पदं स्वन् इति शब्दः श्वा श्वानौ श्वानः प्रथमा एकवचने श्वा भवति। एषः शब्दः जन्तुविशेषवाचकः। कुक्कुरः इति। पार्श्वस्थं पार्श्वम् इति पदं समीपतार्थकं पदं। पार्श्वे स्थ इति शब्दः यः अस्ति, स्था धातोः क प्रत्ययेन स्थ इति शब्दः सिद्ध्यति। पार्श्वे तिष्ठति इति पार्श्वस्थः, समीपस्थ इति अर्थः। अत्र द्वितीया एकवचने अस्ति, पार्श्वस्थः पुल्लिङ्गे अस्ति, द्वितीया एकवचने रामशब्दः पार्श्वस्थ। विलोक्य लोक्री दर्शने धातुः वि उपसर्गपूर्वक लोक्री दर्शने धातुः ल्यप् प्रत्ययेन विलोक्य इति अव्ययपदम्। लेवन्त क्रियापदम्। न इति निषेधार्थकम् अव्ययम्। शङ्कते शङ्कार्थे धातुः वर्तते। शङ्क शङ्कते शङ्कां करोति इति अर्थः। शङ्क धातोः आत्मनेपदी लट्लकारे शङ्कते शङ्किते शङ्कन्ति इति रूपम्। न इति निषेधार्थकम् अव्ययम्। हि इति अवधारणार्थे पादपूर्णार्थे निश्चयार्थे एतादृशेषु एतादृशेषु अर्थेषु हि शब्दः अव्ययशब्दः पठितः। गणयति गणसंख्याने धातुः चौरादिकः धातुः चुरादिगण पठितः। गणयति गणयन्तः गणयति गणयतः गणयन्ति एवं रूपाणि भवन्ति। तत्र लट् लकारस्य प्रथमपुरुषस्य एकवचने गणयति क्रियापद। क्षुद्रः निकृष्टः रामशब्दवत् प्रथमा एकवचने। जन्तुः जन्तु शब्दः उकारान्तः पुल्लिङ्गः भानुशब्दः। प्राणी सामान्य वाचकः शब्दः जन्तुः। परिग्रह फलगुता ग्रह धातुः भावे घञ प्रत्ययेन ग्रह इति शब्दः भवति। परिउपसर्ग परिउपसर्गः पूर्वमस्ति, अतः परिउपसर्गपूर्व ग्रह धातोः घञ प्रत्ययेन परिग्रह इति शब्दः भवति। तस्य अर्थः स्वीकृतिः। फल्गु इति शब्दः असारं फल्गुः। अमरकोशस्य वाक्यानुसारम् अस्य फल्गु शब्दस्य अर्थः भवति निरर्थकता, असारता, सारविहीनता। फल्गु इति शब्दः असारं निरर्थकम् इत्यादिषु अर्थेषु पठितः। तत्र उकारान्तः पुल्लिङ्गः, तस्य भावः फल्गुता, मनुष्यस्य भावः मनुष्यता इति। द्वितीया एकवचने फल्गुता इति शब्दः। एवम् एतेषां परिचयः अस्ति। इदानीं वाक्ययोजनानिर्माणं नाम अन्वयविधानं क्रियते। तर्हि अत्र गणयति इति प्रथमा क्रिया, शङ्कते इति द्वितीया क्रिया, विलोक्य इति तृतीया क्रिया।
एवं तिसृभिः क्रियाभिः अत्र विलोक्येति लेवन्त क्रिया अस्ति, शङ्कते इति तिङन्त क्रिया, गणयति इति तिङन्त क्रिया। एवं तिसृभिः क्रियाभिः सम्बद्धः एकः एव एक एव कर्ता अस्ति, स्वा। स्वापदवाच्यः कुक्कुरः, कुक्कुरः जन्तुविशेषः। वाक्यार्थः भवति स्वा विलोक्य न शङ्कते। स्वा विलोक्य न शङ्कते। अन्यत् क्रियापदमस्ति गणयति इति, गणयति इति क्रियापदस्य कर्ता अस्ति जन्तुः। एवम् अन्वय अस्ति स्वा न शङ्कते, प्रधानं वाक्यम्। किं कृत्वा न शङ्कते इति आकाङ्क्षायाम् अन्वय विधानं क्रियते। स्वा कृमिकुलचितं लालाक्लिन्नं विगन्धि जुगुप्सितं निरामिषं नरास्ति निरुपमरसं प्रीत्या खादन् पार्श्वस्थं सुरपतिम् अपि विलोक्य न शङ्कते। एवं अन्वय हि प्रति अंतिम चरणस्य हि क्षुद्रः जन्तुः परिग्रह फलगुतां न गणयति। एवं अन्वयः अत्यन्तं स्पष्ट एव। स्वा कृमिकुलचितं लालाक्लिन्नं अपि विलोक्य पार्श्वस्थम् अथवा पार्श्वस्थं सुरपतिमपि विलोक्य न शङ्कते एवं गणयति इति अन्वयः भवति। अधुना अस्य व्याख्या कथं क्रियते, कथं कर्तव्या इति चेत् स्वा, स्वा नाम कुक्कुरः। यः सर्वेषां प्रायिकाणां सर्वेषां जनानां गृहे द्वारपालरूपेण कश्चित् जन्तुः अवस्थितो भवति, दौर्वारिकरूपेण, सः स्वा पदवाच्यः। समझ गए होंगे? स्वा कुक्कुरः। एवं कुक्कुरः नरास्थि खादन् वर्तते। नरस्य अस्थि कीकस हड्डी विशेषं प्रीत्या खादन् अस्ति। पार्श्वे देवराज इंद्रः अपि अस्ति, किन्तु सः खादन क्रियायां तथा मग्नः अस्ति। सः पार्श्ववर्तिनं समीपे स्थितं देवराजमपि इंद्रमपि न विलोक्य शङ्कते। सेवाशयः स्वा नाम कुक्कुरः कृमिकुलचितं। नरास्थि कीदृशमस्ति, नरस्य अस्ति तस्य विशेषता उच्यते। कृमिकुलचितं, कृमीणां कीटकानां, कुलं नाम समूहः। तो कृमिकुलेन कीटसमूहेन चितम् अस्ति, ओतप्रोतं वर्तते, व्याप्तं वर्तते। किं नरास्थि, पुनः कीदृशं, लालाक्लिन्नं, लालया मुखस्थ जल स्रावेण क्लिन्नं वर्तते, आर्द्रीभूतं वर्तते, आर्द्रितं वर्तते। मुखस्थ जल स्रावेण, लालया इत्यस्य अर्थः क्लिन्नं नाम आर्द्रितं वर्तते। स्वादु रस जलेन पूरितं वर्तते। विगन्धि अस्ति, सुगन्धि नास्ति, विगन्धि दुर्गन्धयुक्तं वर्तते, अत्यन्तं दुर्गन्धायते। तो विगन्धि नाम
विकृतः गन्धः वर्तते यस्य, अतः दौर्गन्ध्ययुक्तं, पुनः जुगुप्सितं वर्तते, घृणितं वर्तते, तत्र अन्ये अपि कीटाः तत्र परितः मण्ड्यमानाः सन्ति, परिभ्रमन्तः सन्ति, अतः तेषाम् उपस्थित्या मक्षिकादिभिः मक्षिकादिभिः सत्या सः पदार्थः जुगुप्सितः। जुगुप्सितं नाम अत्यन्तं घृणितं। पुनः नरास्ति वर्तते, एतादृशं निरामिषं नरास्ति। आमिषं नाम मांस भोजनम, तो निरामिषं नरास्ति नाम मांस शून्यम, यस्य उपरि मांस चर्म नास्ति, मांस शून्यम, मांस रहितम, नरस्य मनुष्यस्य अस्थि, हड्डी, कीकस इति कथ्यते संस्कृते। कीकस कुल्यम अस्ति, तो कीकस, कीकसं तत् प्रीत्या खादन्, प्रीत्या खादन् वर्तते, प्रीतिपूर्वकम्, अत्यन्तं स्नेहभावेन स खादन् नाम चर्वयन्, तस्य कर्मणः एकं विशेषणं दत्तमस्ति, निरुपमरसं। नाम तथा सः प्रीत्या खादन् वर्तते, त अद्वितीयः रसः स्यात्। तो निरुपमः, निर्गता अस्ति उपमा यस्मात् सः निरुपमः, नाम अपूर्वः रसः, आनन्दः, रसः, स्वादः यस्मिन् यथा स्यात् तथा। तो निरुपम रसम नाम अपूर्व आनंद, अपूर्व स्वादम अनुभवन प्रीत्या खादन वर्तते। प्रेम पूर्वकम खादन नाम आस्वादयन, चर्वयन, सह स्वा पार्श्वस्थम, पार्श्वे आगतम सुरपतिम अपि, देवानां रक्षकम इंद्रम अपि विलोक्य दृष्ट्वापि सः तत्र कश्चित् मत्तः अतिरिक्तः कश्चित् स्थितः इति विलोक्यापि न शङ्कते, शङ्कालुः एव न भवति, शङ्कारहितः भवति, शङ्कां न करोति, न लज्जते, न च जिह्रेति इति आशयः। अरे किमपि खादन् वर्तते, अपरः जनः आगच्छति, वयं कीदृशमपि अन्नं भुञ्जानः वर्तामहे, तदा तत् अन्नं तत्रैव स्थगयामः, आगन्तुकस्य स्वागतं कुर्मः खलु। एतादृशी एषः सः जन्तुः, तत्रापि अधमः जन्तुः, तत्रापि तस्य अधमं कार्यं, किन्तु सः निर्भीतः, निर्भीकः खादन् वर्तते। सुरपतिमपि, पार्श्वस्थं सुरपतिमपि, देवराज इन्द्रमपि विलोक्य निरीक्ष्य न शङ्कते, शङ्कामेव न करोति। अतः ही नाम युक्तमेव, उचितमेव, ही नाम युक्तमेव, उचित ही है। कहा गया है क्षुद्रः जंतुः, क्षुद्र बुद्धिः, क्षुद्र बुद्धिमान, क्षुद्र धीः, क्षुद्रः जंतुः प्राणी, परिग्रह फलगुताम, परिग्रहस्य नाम स्वीकृतस्य वस्तुनः, फलगुताम नाम असारताम, निरर्थकताम न गणयति, न अनुभवति, न मननी करोति इति आशयः।
कथनस्य आशयः अस्ति जो क्षुद्र बुद्धि वाले व्यक्ति हैं, जिनकी मानसिकता अत्यंत संकलन करने में ही है, किसी का हो चाहे जो हो, केवल खाना ही है, संकलन करना है, ऐसी तुच्छ मानसिकता वाले जो प्राणी हैं, ठीक है, क्षुद्र क्षुद्र प्राणी बोलते हैं उन्हें, अधम प्राणी, ऐसे मनोविकार से जो युक्त जो हैं क्षुद्र प्राणी, जो केवल ना उन्हें समाज से कोई मतलब, ना दुनियादारी से, ना जगत प्रपंच से, ना घर से, ठीक है, ऐसे जो प्राणी हैं, प्राणी शब्द से कहा गया है, किसी का नाम नहीं लिया गया है, मनुष्य या पशु, ना प्राणी, ऐसे जो क्षुद्र जंतु हैं, क्षुद्र प्राणी हैं, प्राणवान जो हैं, वो जगत की दृष्टि से निंदित पदार्थ को भी लेकर के, उसको पुनः लेकर के भी उसकी त्याग नहीं करते, उसका त्याग नहीं करते, त्याग कर दिया तो उनकी इमेज डाउन हो जाएगी, त्याग नहीं करते हैं। इसलिए बता रहे हैं कि जैसे एक कुकुरहा, कुत्ता हिंदी में बोलते हैं, जैसे तिर्यक योनि में उत्पन्न प्राणी कुत्ता है, वो कृमियों से, कीटों के समूह से व्याप्त, और लाला क्लिन्न जो है मुख जल के स्राव से भरा हुआ, कृमि कुलचितम लाला क्लिन्नम विगंधी, और अत्यंत दुर्गंधता से भरा हुआ और जुगुप्सित घृणा का जो स्थान है, ऐसा जो निरामिष मांस के लथाल से, मांस के से रहित किसी नर की हड्डी को जो है निरुपम रसम, अपूर्व रस के साथ, अपूर्व स्वाद के साथ प्रीति पूर्वक खा रहा है, ऐसा खाता हुआ वो जंतु, यदि उसके समीप में देवराज इंद्र ही क्यों ना हो, तो ऐसा तन्मयता से खाने वाला व्यक्ति अधम, वो आए हुए समीपस्थ व्यक्ति को भी देख करके ना तो उचित अनुचित का अनुभव करता है, ना ही उसे तवज्जो देता है। तो ना एक तो कार्य कर रहा है अत्यंत हीन कार्य, उसमें भी हीन कार्य में उसकी हठ धर्मिता देखिए, उसी को बता रहे हैं, ऐसा प्राणी देवराज इंद्र को भी बगल में खड़ा देख करके शंका नहीं करता, लज्जा नहीं करता है। तो किसी ने सही कहा है, ही पद से कह रहे हैं युक्तम एवं, किसी ने सही कहा है, क्षुद्र जंतु, जो क्षुद्र बुद्धि वाले व्यक्ति हैं, क्षुद्र मानसिकता वाले व्यक्ति, जिन्होंने पदार्थ ले लिया है, निंदित है अनिंदित है, ऐसी परवाह किए बिना ही उस पदार्थ को ले रखे हैं, उसकी सारता है असारता है, निरर्थकता है, उससे कोई मतलब नहीं, बड़े चाव से उसका आस्वादन कर रहे हैं, उसके जो है प्रयोजनता अप्रयोजनता, उस तत्व को लिए उससे कोई फायदा है या नहीं है, उसकी सारता सार्थकता निरर्थकता के विषय में नहीं सोचते, ऐसे अधम व्यक्ति, अधम प्राणी, यही आशय है हिंदी में। इसलिए कहा कुकुरः कृमिभिः व्याप्तं लालया क्लिन्नं मुखजलस्रावेन पूर्णं दुर्गन्धयुक्तं जुगुप्सितं जुगुप्सायाः स्थानमयं निरामिषं मांसेन रहितं नरस्य मनुष्यस्य अस्थिविशेषं निरा निरुपमरसं प्रीत्या खादन् अपूर्व स्वादम अपूर्व आस्वादम अनुभवन प्रीतिपूर्वकम प्रेमपूर्वकम खादन चर्वयन पार्श्वस्थम समीपस्थम देवराजम इंद्रमपि
विलोक्य दृष्ट्वा न शङ्कते न भीतो भवति। अहं किं करोमि? इदं मया क्रियते यद् उचितं न वा? एतादृश ज्ञानं यः न करोति, ज्ञान विज्ञान सम्मान एतत् तृतीयमपि यः कोणे स्थापयति, उचित अनुचित उचितानुचितयोः औचित्य अनुचित्यस्य विषयं यः दूरे स्थापयति, तादृशः जनः न शङ्कां करोति न च भीतो भवति। केनचित् उचितमेव कथितं क्षुद्रः जन्तुः, ये क्षुद्रबुद्धयः दुर्बुद्धयः भवन्ति प्राणिनः, ते परिग्रहस्य प्राप्तवस्तुनः फलगुतां निरर्थकता विषये गणनां न करोति इति आशयः। आशय स्पष्ट है। तो देखिए, अत्र छन्दः वर्तते हरिणी छन्दः। हरिणी छन्दसि सप्तदश वर्णाः भवन्ति। उत्तमं छन्दः वर्तते, तस्य लक्षणं वर्तते न समरसला गः षड्वेदैर्हयैर्हरिणी मता। ये न समरसलागः षड्वेदैर्हयैर्हरिणी मता। न इत्यनेन नगणः, स इत्यनेन सगणः, म इत्यनेन मगणः, र इत्यनेन रगणः। न समरस, पुनः स इत्यनेन सगणः, ल इत्यनेन लघुः और गः इत्यनेन गकारेण गुरुः। एवं तु गणविधानम्। तदनन्तरम् अस्ति यतिविधानम्। कुत्र कुत्र यतिः विधेया। यतिः नाम अल्पविरामः। कुत्र विधेया? तत्र षड्, षड् इत्यनेन गृहस्थानां रसानां षड् संख्या निश्चिता, अतः षड् रसः। अत्र षड्भिः अक्षरैः यतिः भवति। वेदाः चत्वारः, चतुर्षु अक्षरेषु यतिः भवति। पुनश्च हयैः, हय नाम अश्वाः, सप्त अश्वाः भवन्ति, अतः सप्तेषु अक्षरेषु सप्तसु अक्षरेषु यतिः भवति। नाम आरंभे प्रथमा यतिः भवति षष्ठे अक्षरे, तदनन्तरं च भवति चतुर्थे अक्षरे, तदनन्तरं च सप्तमे अक्षरे। एवं रीत्या सप्तदश वर्णाः भवन्ति हरिणी छन्दसि इति अत्र स्पष्टम्। अत्र बीभत्सरसः वर्तते। इदम् उदाहरणम् अन्यैः अपि आलङ्कारिकैः रसप्रकरणनिरूपणे बीभत्सरसं निरूप्य तद उदाहरणतया इदं पद्यं ते व्याख्यान्ति। अत्र बीभत्सरसः रसालङ्कारयोः द्वयोः काव्यं प्रति चमत्कारहेतुता स्वीकृता, अतः अत्र बीभत्सरसः वर्तते। केषाञ्चन पदानां विषये विशेषदृष्टिं स्थापयामः। अत्र कृमि इति पदं कथं सिद्ध्यति? एकं सूत्रं वर्तते। क्रमित इति नाम क्रमुपादविक्षेपे धातुः वर्तते। तत्र औणादिक गणः, औणादिक गणेन एषः शब्दः साधितः। क्रमित मिषति स्तम्भामतः इच्च इति सूत्रेण तत्र क्रमु इति शब्देन
इन प्रत्ययेन क्रमी इति शब्दः भवति। इन इत्यनेन इकारः विशिष्यते। क्रमो इत्यनेन ककारोत्तरवर्तीयः रेफः इज्ञणः सम्प्रसारणम् इत्यनेन रु इति रेफ इति स्थाने रु भवति। अतः क्रमो इति क्रि भवति। म इति इ अस्ति क्रमी इति भवति। क्रमिः नाम कीटः। कृमीणां हरीणां कृमीणां कुलं कृमिकुलं। तो कृमिकुलेन चितं कृमिकुलचितं। तत्पुरुषगर्भित तत्पुरुष समासः। लालया क्लिन्नं लाला क्लिन्नं। विकृतः गन्धः यस्य सः विगन्धि। तो यस्य सः न यस्य तत् विगन्धि। निरुपम रसम निर्गत उपमा यस्मात् सः निरुपमः। निरुपमः नाम यस्य उपमा केनचिदपि कर्तुं न शक्यते। तुलना उपमा नाम सादृश्यम्। निरुपमः नाम अपूर्वः। रसः रस आस्वादने धातुः रस्यते इति रसः। एवं रस इति पदार्थः भुवर्थकः। रस शब्दः काव्यशास्त्रे नवसु रसेषु प्रयुज्यते। शृङ्गारादयः लोके षट्सु रसेषु प्रयुज्यते। मधुर आम्ल लवण कटु कषाय इत्यादि। तिक्तभेदा इति षड्रसः। तत्र रस इति पदेन तन्त्रशास्त्रे वीरशैव दर्शने पारद इति कश्चित् धातुः तदर्थं रस शब्दः प्रयुक्तः। रस इति शब्दस्य विषम दुग्धम जलम अमृतम पारद इत्यादयः अर्थाः अपि पठितः। रस इति पदेन योगशास्त्रदृष्ट्या अपि रसपदार्थः विचारितः। अत्र रसः नाम स्वादः। निरुपमः रसः यस्य तत् निरुपमरसं बहुव्रीहि। नरस्य अस्ति नरास्ति। निरामिषम आमिषम नाम मांसभोजनम। तो निर्गतम आमिषम यस्मात् तत् निरामिषम मांस रहितम। सुराणां पतिः सुरपतिः। एवं पति शब्दः हरि शब्दः किंचित पृथक्तया चलति। यदि स्वतंत्रः शब्दः प्रयुज्यते पतिना न भवति पत्या भवति तृतीयकवचने। किन्तु पति शब्दस्य यदि केनचित् शब्देन समासः भवति तदा पति शब्दस्य रूपं हरि शब्दवत् एव चलति। पार्श्वे तिष्ठति पार्श्वस्थ तं पार्श्वस्थ। एवमस्ति। अत्र असार असारं फल्गु इति अमरकोशानुसारं फल्गु इति शब्दस्य अर्थः निरर्थकम्। फल्गुनः भावः फल्गुता। अत्र तल प्रत्ययेन फल्गुता इति शब्दः रमाशब्दवत्। एवं जन्तु इति शब्दः अस्ति अमरकोशस्य वचनमस्ति। प्राणी तु चेतनो जन्मी जन्तुर्जन्युर्शरीरः शरीरिणः। एवं तत्र पर्यायः उक्तः। प्राणी तु चेतनो जन्मी जन्तुर्जन्युर्शरीरिणः। जन्तु नाम प्राणधारी। अत्र विशेषधिया किमपि वक्तव्यं नास्ति। एवम् अद्य पाठः अत्रैव विरमति। भवतां प्रश्नः अस्ति चेत् प्रष्टुं शक्यते। हम्म, आप लोगों में से किसी के प्रश्न हो तो अवश्य पूछ सकते हैं।